श्री शनैश्चर कृत श्री नृसिंह स्तुति सुलभ भक्ति युक्तानां दुर्दर्शो दुष्ट चेतसाम् अनन्य गतिकानां च प्रभुर्भक्तैकवत्सलः शनैश्चरस्तत्र नृसिंहदेव स्तुतिं चकारामल चित्तवृत्तिः प्रणम्य साष्टाङ्गमशेष लोक किरीटनीराजित पाद पद्मम् श्रीशनिर्वुवाच यत्पादपङ्कजरजपरमादरेण संसेवितं सकलकल्मषराशिनाशम् कल्याणकारकमशेषनिजानुगानाम् सत्त्वं नृसिंहमयि देहि कृपावलोकम् सर्वत्र चञ्चलतया स्थितया हि लक्ष्म्या ब्रह्मादिपल्यपतया स्थिरयान्यसेवी पातारपिण्डयुगलं परमादरेण सत्त्वं नृसिंहमयि देहि कृपावलोकम् यद्रूपमागमशिरप्रतिपाद्यमाद्यम् आध्यात्मिकादिपरितापहरं विचिन्त्यम् योगीश्वरैरपगता किल दोषसङ्गैः सत्त्वं नृसिंहमयि देहि कृपावलोकम् प्रह्लादभक्तवचसा हरिराविरास स्तम्भे हिरण्यकशिपुं यवुदार भावः ऊर्वो निदाय उदरं नकरैर्ददार सत्त्वं नृसिंहमयि देहि कृपावलोकम् योनैजभक्तमनलाम्बुदिबोधरोग्र शृङ्गप्रपातविशदन्ति सरीसृपेभ्यः सर्वात्मकपरमकारुणिकोररक्ष सत्त्वं नृसिंहमयि देहि कृपावलोकम् यन्निर्विकारपररूपविचिन्तनेन योगीश्वराविषयपीतसमस्तरागाः विश्रान्तिमापुरविनाशवतीं पराज्ञाम् सत्त्वं नृसिंहमयि देहि कृपावलोकम् यद्रूपमुग्रपरिमर्दनपापशाली संचिन्तनेन सकलागविनाशकारी भूतज्वरग्रहसमुद्भवभीतिनाशम् सत्त्वं नृसिंहमयि देहि कृपावलोकम् यस्योत्तमं यशवुमापतिपद्मजन्म शक्रादिदैवतसपासु समस्तगीतम् शक्यैव सर्वशमलप्रशमैकदक्षम् सत्त्वं नृसिंहमयि देहि कृपावलोकम् इत्थं श्रुत्वा स्तुतिं देवः शनिना कल्पितां हरिः उवाच ब्रह्मवृन्दस्तम् शनिं तं भक्तवत्सलः श्रीनृसिंह उवाच प्रसन्नोऽहं शनेतुभ्यं परम्परयशोभनं यं वाञ्छसि तमेव त्वं सर्वलोकहितापहम् श्रीशनिर्वाच नृसिंहत्वं मयि कृपां कुरु देव दयानिदे मत्वासरस्तव प्रीति खरस्याद्देवतापते मत्कृतं त्वत्परं स्तोत्रं शृण्वन्ति च पठन्ति च सर्वान् कामान् पूरयेताः तेषां त्वं लोकभावन श्रीनृसिंह उवाच तथैवास्तु शनेऽहं वै रक्षो भुवन संस्थितः
bhakta kaman pura yishye vamma maikam vacha shrunu matkrutam matparam stotram yah pate chrunu yachayah dvadashashtama janmastat tvatpayam mastu tasya vai shanir naraharim devam tateti pratyuvachah tata parama santushtah jayeti munayo vadan Shri Krishna uvacha idam shanaischarasyata nrusimha deva sampadame tattavanam cha manavah shrunoti yashravayate cha bhaktya sarvanyavishtani cha vindate dhruvam iti Shri Shanaishchara Krutam Shri Nrusimha Stuti Samaptam Hari